श्री सुदर्शनाय हेतिराजाय नमः। अथ पुरुषवर्णनं षष्ठमं। ज्योतिश्चूडालमौलिस्त्रिनयनमदनः षोडशोत्तुङ्गबाहुः प्रत्यालीढेन तिष्ठन् प्रणवशशधराधारषट्कोणवर्ती निस्सीमेन स्वधाम्ना निखिलमिव जगच्क्षेमवन्निर्विमानः भूयात् सौदर्शनो वः प्रतिपटपरुषः पुरुषः पौरुषाय वाणी पौराणिकीयं प्रदेति महितं प्रेक्षणं कैटभारे शक्तिर्यस्येषु दंष्ठानकपरिशुमुखा व्यापिनी तद्विभूत्यां कर्तुं यत्तत्त्वबोधो न निशितमतिभिः नारदाद्यश्च शक्यः दैवीं वो मानुषीं चक्षिपदु सविपदं दुस्तरामस्त्रराजः रूढस्थारालमाले रुचिरदलनशै श्यामलशस्त्रजालै ज्वालाभिस्सप्रवालः प्रकृतिकुसुमबद्धसङ्गैः स्फुलिङ्गैः प्राप्तानां पादमूलं प्रकृतिमधुरयाच्चाय्यात्तापहृद्वः दत्तामुद्वः प्रगाण्डाफलमभिलषितं दुष्टसङ्कल्पवृक्षः धाम्नामैरं मदानां च चिरस्थायिनां द्वादशानां मार्ताण्डानां समूहं महैव बहुलां रत्नवासामिवर्ध्यम् अच्छिस्सङ्घातनेके कुतशिखिनां भाडभाग्रेसराणां शङ्कन्ते यस्य रूपं स भवतभवतां तेजसे चक्रराजः उग्रं पश्याच्चमुद्यद्भ्रुकुटितमकुटं कुण्डलिस्पष्टदंष्ट्रं चण्डास्त्रैर्बाहुदण्डैलसदनसमक्षोमलाक्षोरुकाण्डं प्रत्यालीढस्थपादं प्रदेतु भवतां पालनव्यग्रमग्रे चक्रे शोकालकाले भटविकटटोपलोपाय रूपं चक्रं कुन्तं कृपानां परशुहुता वहावङ्कुशं दण्डशक्ति शङ्कं कोदण्डपाशौ हलमुसलगदा वज्रशूलां च हेतीन् दोर्भिस्सव्यापदव्यैः दददतलबलस्तम्भितारादिदर्पैः ईहस्तेजोऽभिमानी नरकविजयनोच्छ्रम्बतां सम्पदेवः पीतं केशेरिपोरप्यसृजरतपदे संश्रितेऽप्युत्कटाक्षं चन्द्रादः कार्यन्त्रे वपुषि च दलने मण्डले च स्वराङ्गं हस्ते वक्त्रे च हेते स्तवकितमसमं लोचने मोचने च स्तादस्थोकाय धाम्ने सुरवरपरिसत्सेवितं दैवतं महा चित्राकारैस्वचारैर्मितसकलजगच्छागरोकप्रतापः मन्त्रं तन्त्रानुरूपं मनसि कलयतो मानयन्नात्मगुह्यान् पञ्चाङ्गस्फूर्तिनिर्वर्तितरिपुवजयोत्थामश्चन्नामगुणानां लक्ष्मीं राजासनस्थो विदलतु भवतां पुरुषश्चक्रवर्ती अक्षावृत्था भ्रमालान्यरविवृतचण्डचण्डध्युतेने ज्वालाजालावलीढस्फुटदुडुपटले पाण्डुदिङ्मण्डलानि चक्रान्ताक्रान्तचक्राचलचलितमही चक्रवालार्तशेषानि अस्त्रग्रामाग्रिमस्य प्रददतु भवतां प्रार्थितं प्रस्थितानि शूलं त्यक्तात्मशीलं श्रोणिरनुकगृणिः पट्टितस्पष्टसादः शक्तिशालीनशक्तिकुलिशमकुशलं कुण्ठधारकुटारः दण्डश्चण्डत्वशून्यो भवति तमधनरयत्पुरस्थास्तवस्तात् ग्रस्ताशेषस्त्रगर्वोरदचरणपतिः कर्मणेशार्मणाय क्षुम्ना जानय्यबृन्दं क्षुभितरदगनं सन्नसान्याख्ययूथं क्ष्वेलासं ब्रह्महेला कलकलविगरत्पूर्वगीर्वाणगर्वं कुर्वाणः साम्परायं रथचरणपतिः स्थेयसिम्प्रशस्तिं दुग्धां दुग्धाब्धिवासं भजविवशुनाशीरनाशीरवर्ते दृह्यद्धोषालिमालिप्रहरणरभसो तारिते भैनिते ये विध्राते द्राक्प्रयुक्तप्रदनभुवि परावर्तमानि न भर्त्रा निर्जित्य प्रत्यनेकं निरवधिकचरद्धास्तिकास्वीयरध्यं पद्यं विश्वस्य दाश्वान् पदेतु भवतो हेतिरिन्द्रानुजस्य नन्दिन्यानन्दशून्ये गरति गणपतो व्याकुले बाहुले ये चण्डे चाकित्यकुण्ठे प्रमदपरिषदि प्राप्तवत्यां प्रमादम् उच्छिद्याजो बलिष्ठं बलिजभुजोनं यो तदा वादिभिक्षो भिक्षां तत्प्राणरूपां स भवदकुशलं कृष्णहेतिक्षिणोतु रक्तोघाव्यक्तमुक्ता फलतलद्वीजवृद्धौ महाब्धौ सन्ध्यासम्बन्धताराजलधरशबलाकाशनीकाशकान्तौ गम्भीरारम्भमम्बशरमकुलं वेदविघ्नं विनिघ्नं निर्विघ्नं वः प्रसूतां व्यपगदविपदं सम्पदं चक्रराजः काशी विप्रोष चैद्यक्षपनधनजदं स सूर्यापिदान ग्राहद्वेदात्वमालित्रुटनमुखकथा वस्तु सत्कीर्तिगाथा गीयन्ते किन्नरिभिः कनकगिरिगुहा गेहिनीभिर्यधिया देयाधैदेयवैरिः सकलभुवनश्लाघनीयां श्रियं वः नानाभर्णान्भिर्वृण्वन् विरचितभुवनानुग्रहान् विग्रहान् यः चक्रेष्वष्टासुमृष्टासुरवरतरुणी कण्टकस्तूरिकेषु आताराधर्णमाला वदिषु वसतिः पुरुषोपसवध्यात्
वेद्भैरुद्धूततत्त्वैरुपहितमपहिध्वान्तमध्वान्तवर्ति द्वात्रिंशत्षोडशाष्टप्रभृतिपदिभुजस्फूर्तिभिर्मूर्तिभेदैः कालाद्ये शक्रषट्के प्रकटितविभव पञ्चकृत्यानुरूपम् अर्थानामर्थितानामहरकरकिलं निर्विलम्बै विलम्बै कुर्वाणो भक्तवर्गं कुशलिनमुमता धायिदघ्रामणीर्वः कोणैरन्नैः सरोजैरपि कपिशगुणषद्भिरुद्भिन्नशोभे श्रीवाणी पूर्विकाभिः ददति विकसितशक्तिभिः केशवाधीन् तारान्ते भूपुरादौ रदचरणकथा शान्तखड्गाङ्गिताशे यन्त्रे तन्त्रोदिते वस्फुटपदपदं लक्ष्मी सकस्य दंष्ट्वा कान्त्या कढारे कपटिकीर्तनो कैटभारे रदस्तात् ऊर्ध्वं हासेन विद्धे नरहरिवपुषो मण्डले वासवीये प्राक् प्रत्यक्सान्त्यसान्द्र च विभरवरिते व्योम्नि विच्छोदमानः दैतेयोत्प्रातसंशीरविरिवरः वस्त्रराजोर्जम्बः कोणे क्वापि स्थितोऽपि त्रिभुवनविततश्चन्द्रधामापि रूक्षः रुक्मश्छायोऽपि कृष्णाकृतिर्मयोऽपि आश्रितत्राणकारे धारासारोऽपि दीप्तो दिनकररुचिरोऽप्युल्लसत्तारकश्रीः चक्रे सच्चित्रभूमा वितरतुमितत्रासनं शासनं वः शुक्लश्चक्रस्थहस्ते सह दहनकलां कालतेयं न कालः किं वो रक्षांसि रक्षा तव पदतुपदे यादसां पादसेवा वायो हृद्योऽपि भर्तुस्त्यजधनदमदं सेव्यतां त्रयम्बकेति प्राहुर्यद्यन्त्रपाला सधनुजविजयी हन्तु तन्त्रातां वः गायत्र्यज्ञानचक्रे प्रथममनसकस्मेरपत्रारविन्दे बिम्बं वष्णे त्रिकोणं वहति जे जयाध्यष्टशक्तो निषन्न शोकं वो शोकमूले पदसविदसद्भीम भीमाक्ष भीमा पुंसो दिव्यास्रदामा पुरुषहरिमयी मूर्तिरस्य त्वपूर्वा आश्चात्या शोकपुष्पप्रकरिणि पतितैः प्राप्तरागं परागैः सन्ध्यारोचिः सगन्धैः स्वपदशशधरं प्रेक्षतारानुशक्तं पद्मानाबद्धकोशानिव सुरनिवहैरञ्जलीं कल्प्यमानां चक्रादिशोऽभिनन्दं प्रदिशतु सदृशीमुत्तमश्लोकतां वः रक्ताशोकस्य वेदस्य च विहितपदं प्राप्तचाकस्य मूले चक्रैरस्त्रैस्तदादिरपि महितचतुर्बाहुदण्डम् आसीनं भासमानं स्थितमपि भयतस्त्रायतां तत्त्वमेकं पश्चात्पूर्वत्र भागे स्फुटतरहरिता मानुषं झानुषाद्वः प्राणे दत्तप्रयाणे मुषितदिशि दुषितक्तसारे शरीरे मत्यां व्यामोहवत्यां स्वतमसि मनसि व्याहुते च चक्रान्तर्वर्ति मृत्युपदिभयमुभयाकारचित्रं पवित्रं तेजस्ततिष्ठतां वस्त्रिदशकृधनं तीक्ष्णदंष्टम् यस्मिन् विन्यस्य भारं विगेन जगतां जङ्गमस्थावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यत्युधारामिहाराम् आरोग्यं बोधिमायुकृतमिह बहुना इत्यदास्तापदं वः तत्तत्सद्यः समस्तं दिशतु स पुरुषो दिव्यहेत्यक्षवर्ति यस्मिन् विन्यस्य भारं विगेन जगतां जङ्गमस्थावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यत्युधारामिहाराम् आरोग्यं बोधिमायुकृतमिह बहुना इत्यदास्तापदं वः तत्तत्सद्यः समस्तं दिशतु स पुरुषो दिव्यहेत्यक्षवर्ति पद्यानां तत्त्वविद्यादिमनिगिरिशविध्यङ्गसङ्ख्याधराणाम् अर्चिष्वङ्गेषु नेम्यादिषु परमतपुंसि षड्भिंशतेष्ट सङ्घैः सौदर्शनं यः पठति कुदमिदं कूरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीं कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीसुदर्शनाय हेतिराजाय नमः।